वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वासां च कृते स्वागतं व्याहरामि। अहं प्रोफेसर किशोरचंद्र पाढ़ी। अधुना यः ग्रंथः वर्तते सः ग्रंथः भवति लघुशब्देन्दुशेखरः। लघुशब्देन्दुशेखरग्रन्थस्य संज्ञाप्रकरणं भवति विषयः। इदं प्रथमं पत्रं भवति। अद्य संज्ञाप्रकरणस्य आलोच्य विषय भवति विरामो अवसानं परः सन्निकर्षः संहिता। अत्र सूत्रद्वयं समाश्रित्य व्याख्यानं प्रचलति। पाठस्य मुख्यांशाः भवन्ति विरामो अवसानम् इति सूत्रस्य अर्थनिर्णयः, अभावस्य अमूर्तपदार्थस्य कथं पूर्वापरिभावः इति शंका, अत्र समाधानं परः सन्निकर्ष संहिता इति सूत्रस्य अर्थविवेचनं, तत्र परशब्दार्थ निरूपणं, संहिताधिकारे अवसानसंज्ञायाः पाठो युक्तः, केन संहिता इति निरूपणम्, एतान् विषयान् अधिकृत्य चर्चा करिष्यते। आदौ विरामो अवसानम् इति सूत्रम् आधारीकृत्य चर्चा प्रस्तूयते। आदौ उपक्रमः। पाणिनिना विरामो अवसानम् इति अवसान संज्ञा सूत्रं प्रणीतम्। यद् संज्ञा लोकेऽपि प्रसिद्धा। अवसान शब्दस्य प्रयोगः न केवलं व्याकरणशास्त्रे अपितु लोके अपि प्रयोगः दृश्यते। अवपूर्वकात् शोधातोः ल्युट् प्रत्यये अवसानपदं सिद्धं भवति। अवपूर्वकः स्यतिः ज्ञानार्थकः समाप्तौ अपि वर्तते, अर्थात क्रिया समाप्ति इति अर्थः। व्याकरणे तु अस्य अर्थस्य निवृत्तये विरामः इति उक्तम्। अभावार्थे अवसान संज्ञा विधीयते पाणिनि व्याकरणे। सर्वेषु शास्त्रेषु तत्र कश्चन पारिभाषिक शब्दः वर्तते। अत्रापि पारिभाषिकार्थे अवसान शब्दस्य प्रयोगः कृतः पाणिनिना। केवलम् अभावार्थे अस्य शब्दस्य प्रयोगार्थं विरामो अवसानम् इति सूत्रं पाणिनिना प्रयुक्तम्। कोशे विरामार्थेऽपि अवसान शब्दः प्रयुक्तः। लाघवेन शस्त्रप्रवृत्त्यर्थं संज्ञाकरणं भवति। अस्याः अवसान संज्ञायाः प्रदेशो भवति वावसाने इति सूत्रं। खरवसानयोर्विसर्जनीयः इत्यादि सूत्रम्। अधुना सूत्रार्थः प्रदर्श्यते। अत्र सूत्रे पदद्वयम् अस्ति। विरामः इति प्रथमान्तं पदम्, अवसानम् इति प्रथमान्तं पदम्।
विरमणं विरामः इति व्युत्पत्त्या विपूर्वकात्रम धातुः भावे अर्थे भावे च सूत्रेण घय प्रत्यये विरामः इति रूपं सिद्धं भवति। अतः विराम शब्दस्य अर्थो भवति अभावः। यदि अभावः इति अस्माभिः उच्यते तर्हि कस्य अभावः इति प्रतियोगी आकांक्षा मनसि उदेति। अत्र प्रतियोगी आकांक्षायां शब्दानुशासनस्य प्रकरण हेतोः वर्णानाम् अभावः इति अर्थः आयाति। अतः वर्णानाम् अभावो अवसानसंज्ञः स्यात् इति सूत्रार्थः प्रदर्शितः लिखितेन सिद्धान्तकौमुद्याम्। अनेन सूत्रेण अवसानसंज्ञा विधीयते। अतः संज्ञासूत्रमिदं। संज्ञासूत्रे संज्ञी वर्तते संज्ञापि वर्तते। संज्ञिनम् उद्दिश्य संज्ञा प्रवर्तते। अतः विरामः भवति संज्ञी अवसानं भवति संज्ञा। सूत्रार्थ विषये नागेशस्य मतम् उपस्थाप्यते। वर्णानाम् अभावः विरामः इति अर्थः नागेशेन नाङ्गीकृतः। यतः अत्र पक्षे वर्णस्य अनित्यत्वम् आपद्येत। वैयाकरण सिद्धान्तानुसारेण शब्दः नित्यः। तत्र वार्तिककारेणापि उक्तं सिद्धे शब्दार्थ संबंधे इति। शब्दः नित्यः अर्थः नित्यः तयोः संबंधः अर्थात शब्दार्थयोः संबंधोऽपि नित्यः इति वार्तिककारेण प्रतिपादितम्। भाष्यकारेणापि एतन्मतम् अनुमोदितम्। यदि वर्णस्य अभावः अस्माभिः स्वीक्रियेत तर्हि वर्णस्य अनित्यत्वम् आपद्येत। अतः वर्णानाम् अभावः इति अर्थं स्वीकर्तुं न संभवति इति नागेशस्य अभिप्रायो भवति। अत्र अभावपदेन क्रियायाः अभावो ग्राह्यः इति नागेशः सप्रमाणं समुपस्थापयति। शब्दानुशासन प्रसंगे तु वर्णानाम् उच्चारण क्रियायाः अभावः इत्यर्थः। इत्थं दीक्षितमते वर्णानाम् अभावः अवसानसंज्ञः स्यात् इत्यर्थः। नागेशमते तु वर्णानाम् उच्चारणाभावः अवसानसंज्ञः स्यात् इत्यर्थः। उच्चारणं वर्णोत्पत्ति तद्व्यंजन अन्यतर रूपं तेन शब्दस्य नित्यत्वम् अनित्यत्वम् इति उभयोः पक्षे संगतिः स्यात्। कथं वर्णस्य अनित्यत्वम् इति चेत् तर्हि संग्रहकारः व्याडिः वदति शब्दः नित्यः कार्यश्च कार्य नाम अनित्यः। शब्दस्य नित्यत्वम् अनित्यत्वम् व्याडिना स्वीकृतम्। अतएव यदि उच्चारणं वर्णोत्पत्ति तद्व्यंजन अन्यतर रूपम् इति स्वीक्रियते तर्हि नित्यत्वपक्षे दोषः नास्ति एवं च अनित्यत्वपक्षे अपि दोषः नास्ति। उभयपक्षे संगतिः स्यात्। प्राक्वर्तिनः अभावस्य अवसानसंज्ञा प्राप्नोति इति शंका आगच्छति। वर्णानाम् उच्चारण अनन्तरं यथा वर्णोच्चारण अभावः इति प्रयोगः भवति तथैव वर्णोच्चारणात् प्राक् अपि
वर्णोच्चारण अभावः इति व्यवहारो भवति। यथा रामः इति अस्माभिः उच्चार्यते, तथा राम शब्दस्य उच्चारणम् अस्माभिः कृतं, तदनन्तरम् अभावः आगच्छति, यतोहि अन्यस्य वर्णस्य उच्चारणं न भवति। अतएव वर्णानाम् उच्चारण अनन्तरं वर्णस्य उच्चारणाभावः प्रयोगः। परन्तु यदि राम इति शब्दस्य उच्चारणात् प्राक् कस्यापि वर्णस्य उच्चारणं न जातं, तत्रापि वर्णोच्चारणाभावः इति व्यवहारो दृश्यते। उभयोः समानत्वात् प्राग्वर्तिनः अभावस्य अवसानसंज्ञा प्राप्नोति इति शंका जायते। अस्याः शंकायाः समाधानम् अधुना क्रियते। स च उच्चारणाभावः किंचित् वर्णोच्चारणपूर्वकः इति स्वीकरणीयम्। उच्चारणाभावात् पूर्वं किंचित् उच्चारणम् आवश्यकम्। तदुक्तं भाष्यकारेण कः विरामः इति प्रसंगे आरंभपूर्वक मम विरामः इति उदाहरणं तेन प्रदत्तम्। अर्थात विरामात् प्राक् किंचित् अवश्यं स्यातेव, अतः न दोषः। बोरुपधायाः दीर्घ इकः इति निर्देशः अत्रार्थे प्रमाणं भवति। अत्र रेफस्य पदान्तत्वेन अवसान संज्ञायां विसर्गापत्तिः स्यात्। रेफात् पूर्वं कस्यापि वर्णस्य उच्चारणाभावात् रेफस्य अवसान संज्ञा प्राप्नोति। परन्तु पुनरपि बोरूपधायाः इति निर्देशः कथं प्रमाणम् इति शंका समागच्छति। अस्माभिः आलोचितं यत् बोरूपधायाः इति निर्देशः अत्रार्थे प्रमाणम् इति, किन्तु तदुपरि पुनरपि शंका आगच्छति। तस्मिन्निति परिभाषया खरवसानयोर्विसर्जनीयः इत्यत्र अवसान निरूपित अव्यवहित पूर्वत्व विशिष्टस्य रेफस्य विसर्गः इति अर्थः स्यात्। परन्तु वोरित्यत्र अवसानात् परस्य रेफस्य सत्वात् विसर्गस्य प्राप्तिरेव नास्ति, तत्र पूर्वं किमपि नास्ति। अतः बोरूपधायाः इति निर्देशः कथम् अत्रार्थे प्रमाणम् इति शंका आयाति। अधुना अस्याः शंकायाः समाधानं क्रियते नागेशेन। यदि अवसान संज्ञायाः अप्राप्तौ इदं बोरूपधायाः इति सूत्रं प्रमाणं भवितुं नार्हति, तदा फलाभावात् इष्टसिद्ध्यनुरोधात् व्याख्यानात् च किंचित् वर्णोच्चारण अनन्तरकालिकः एव गृह्यते इति नागेशेन समाहितम्। अवसान संज्ञायाः प्रयोगस्थलं किम् इति विषये विचारः उपस्थाप्यते। वा अवसाने इति सूत्रं भवति। अवसान संज्ञायाः स्थलम् अवसाने परे झलः चरादेशः विधीयते अनेन सूत्रेण। राम शब्दात् पंचमी विभक्तौ एकवचने तत्र
रामातीत्यत्र अयम प्रश्नः आगच्छति। राम पंचमी विभक्तौ एकवचने ङसि, तदनन्तरं ङसि इत्यस्य स्थाने यदा आत् आदेशः भवति रामातीति रूपं भवति। तदनन्तरम् अनेन सूत्रेण वा अवसाने इति सूत्रेण विकल्पेन चर्त्वं भवति। एवं च अपरमपि सूत्रम् अस्ति खरवसानयोर् विसर्जनीयस्य। खरि अवसाने च तत्र विसर्गादेशः भवति। यथा रामः इत्यत्र राम शब्दात् सुविभक्तौ उकारस्य संज्ञायां राम अस् इति अवस्थायां तत्र षकारस्य खर अवसानयोर्विसर्जनीयः इति सूत्रेण तत्र विसर्गः भवति। एतदपि अस्य सूत्रस्य प्रयोगस्थलं भवति। अत्र अभावस्य अमूर्तपदार्थस्य कथं पूर्वापरिभावः इति शंका आगच्छति। यदि विरामः अवसानम् इति सूत्रे विराम शब्दस्य भवति अभावः, अभावः भवति अमूर्तपदार्थः, तत्र पूर्वापरिभावः न संघटते इति शंका भवति। अवसाने परे झलः चरादेशः भवति वावसाने इति सूत्रेण, परन्तु एतादृशो अर्थः कथं संगतं स्यात् इति प्रश्नः आयाति। यतः अवधिमतोः साजात्यम् अपेक्षितम्। अवसान संज्ञा तु अभावस्य एव भवति। अवसान संज्ञावाच्यात् अभावात् पूर्वत्वं परत्वं वा न संभवति। किमर्थमिति चेत् अमूर्तत्वात्। अभाव पदार्थात् एव पूर्वत्वं परत्वं न संभवति, किंतु भाव पदार्थात् कश्चित् पूर्वः कश्चित् परो वा भवति। तथा च वा अवसाने इति सूत्रस्य कथम् अवसाने पूर्वस्य चर्त्वम् इति सूत्रार्थः संगतः स्यात्। अत्र पूर्वत्वं नास्ति एव, अतएव कथं चर्त्वम् इति शंका आगच्छति। अधुना अस्याः शंकायाः समाधानम् उपस्थाप्यते। वस्तुतः अभावस्यापि बुद्धिकृतं पौर्वापर्यं वर्णवतीति नागेशेन समाहितम्। अस्य अयं भावः यत् यथा वर्णानाम् उच्चारित प्रध्वंसित्वात् अस्थिरत्वेन उपश्लेषः पूर्वपरत्वरूपो न संभवति। यतः पौर्वापर्यं स्थिर पदार्थनिष्ठम्। अस्माकं शास्त्रे वर्णस्य उच्चारण प्रध्वंसित्वं स्वीकृतं नैयायिकैः अपि। वर्णाः उच्चारण प्रध्वंसिनः इति। अतएव तस्य स्थिरत्वं नास्ति। एवं च पूर्वपरत्वरूपः उपश्लेषः संबंधः संसर्गः न संभवति। किंतु तत्र बुद्धिगतं पौर्वापर्यम् आरोप्यते। तथैव अभावस्यापि पौर्वापर्यं बौद्धम् एव बोध्यम्। शास्त्रीय प्रक्रिया निर्वाहाय बौद्धिकं पौर्वापर्यं स्वीक्रियते। वैयाकरणैः बौद्धार्थः अंगीकृतः। मंजूषायां
बौद्धार्थ प्रकरणे विस्तृततया विचारो विहितः। यदि बौद्धार्थः अस्माभिः न स्वीकरिष्येत तर्हि एषो बन्ध्या सुतो जाति इति वाक्यस्य अर्थबोधः नैव स्यात्। अतएव बौद्धार्थः वैयाकरणैः अंगीकृतः। अत्रापि बौद्धिकं पौर्वापर्यं स्वीकरणीयम्। इत्थं बुद्धिपरिकल्पितः अवसानपरत्ववर्णः इति कल्प्यते। तेन न कश्चन दोषः आपतति। इत्थं विराम अवसानम् इति सूत्रस्य व्याख्यानम् उपस्थापितम्। अधुना अस्य सारः उपस्थाप्यते। विराम अवसानम् इति संज्ञासूत्रम्। विरामः संज्ञे, अवसानं संज्ञा। वि उपसर्गात् रम धातोः भावे अर्थे घञ् प्रत्यये विरामः इति पदं निष्पन्नम्। विराम शब्दस्य अर्थः अभावः। दीक्षितमते वर्णानाम् अभावः विरामः। नागेशमते वर्णानाम् उच्चारणाभावः विरामः। अवसान संज्ञायाः प्रयोगस्थलं भवति वावसाने इति सूत्रम्। अभावस्य पौर्वापर्यं बौद्धम् इति अस्माभिः वैयाकरणैः स्वीकृतम्। अत्र प्रश्नः अपि समुदेति। अवसाने कथं विरामे अभावे कथम अवसान संज्ञा भवति। यदि एव दत्तेन घटात् इति उच्चरितं, यज्ञदत्तेन घट इति उच्चरितं, तर्हि उच्चारणाभावात् अभावः न विद्यते। अतएव वावसाने इति सूत्रेण चर्त्वं न भवति। अतएव सर्वदा वर्णविशिष्टः अभावः अवसान संज्ञकः इति स्वीकरणीयम्। अधुना द्वितीयं सूत्रं वर्तते परः सन्निकर्षः संहिता। तद्विषये चर्चा करिष्यते। आदौ उपक्रमः। पाणिनिना संधिकार्य विधानाय परः सन्निकर्षः संहिता इति सूत्रं प्रणीतम्। संहिता शब्दस्य बहवो अर्थाः सन्ति। सम्यक् धीयते इति व्युत्पत्त्या धा धातोः कर्मणि अत्त प्रत्यये संहिता इति रूपं निष्पन्नम्। अथवा सम्यक् हितं प्रतिपाद्यं यस्याः सा संहिता इति। अत्र तु मन्वादि प्रणीत धर्मशास्त्रं गृह्यते। मनुस्मृतिः याज्ञवल्क्यस्मृतिः मनुसंहिता इति कथ्यते अस्माभिः। संधानं संहिता इति व्युत्पत्त्या धा धातुः भावे अर्थे अक्त प्रत्ययेपि संहिता शब्दो निष्पन्न। अत्र पाणिनि व्याकरणे अतिशय सन्निधिः इति अर्थे संहिता शब्दो व्यवहृतः। व्याकरणशास्त्रे संहितायाः बहुल प्रयोगः दृश्यते। संपूर्वकात्, निपूर्वकात्, कृशधातोः भावे घञ् प्रत्यये सन्निकर्ष शब्दः सिद्धः। सानिध्यम् इति अर्थः। सन्निकर्षणं सन्निकर्षः। परः, श्रेष्ठः, उत्कृष्टः, अतिशय इत्यर्थः।
पूर्ववर्णोच्चारण अनन्तरमेव जद्वर्णम् उच्चार्यते न तु तत्शून्य अंतराल सद्भावः स परः उत्कृष्टः सन्निकर्षः प्रत्यासत्ति लक्षणः संगीतासंज्ञः इति। काव्यादौ संधिकरणम् अनिवार्यं भवति। एवं च संहितैके पदनित्या नित्याधातुपसर्गयोः इत्यपि नियमो वर्तते। एकपदे संहिता नित्या भवति, धातुपसर्गयोः संहिता नित्या भवति, किन्तु वाक्ये संहिता विवक्षाधीना भवति। अतएव संधि प्रकरणं पाणिनिना प्रणीतम्। अतएव आदौ संज्ञा निमित्तं परस्सन्निकर्ष संहिता इति सूत्रं प्रणीतम्। नेक्स्ट, अधुना परस्सन्निकर्ष संहिता इति सूत्रस्य अर्थः विवेच्यते। संज्ञासूत्रमिदम् अनेन संहिता संज्ञा विधीयते। अत्र सूत्रे त्रीणि पदानि सन्ति। परः इति प्रथमान्तं पदं, सन्निकर्षः इति प्रथमान्तं पदं, संहिता इत्यपि प्रथमान्तं पदम्। अत्र सूत्रे परशब्दो न अन्यार्थकः किन्तु अतिशय विशिष्टार्थस्य बोधकः। सन्निकर्षः नाम सन्निधि, वर्णानाम् अतिशय सन्निधिः संगीतासंज्ञः स्यातिति सूत्रार्थः प्रदर्शितः सिद्धान्तकौमुद्यां लिखितेन। अत्र परः सन्निकर्षः भवति संज्ञे, संहिता भवति संज्ञा। परः सन्निकर्षः संहिता इति सूत्रे परशब्दः वर्तते। परशब्दस्य अर्थः अधुना निर्णीयते। सर्वे शब्दार्थाः कस्यचित् अपेक्षया भिन्नाः भवन्ति, किंचित् अपेक्ष्य सर्वेषाम् अन्यत्वं संभवति। अन्यत्वं केवलान्वयी भवति। यत्सत्त्वे यत्सत्ता, यद्भावे यद्भावः केवलान्वयी भवति। केवलान्वयी नाम सर्वत्र उपस्थिति। अन्यत्वस्य व्यभिचारः अर्थात अभावः न कुत्रापि उपलभ्यते। अतः अन्यस्य अव्यभिचारात् संभव व्यभिचारभ्यां स्यात् विशेषणम् अर्थवत् इति न्यायेन संभव व्यभिचाराभ्यामेव विशेषणस्य सार्थक्यम् अस्ति। अतः परशब्दस्य उपादानं व्यर्थं स्यात्। अर्थात व्यभिचारस्य असंभवात् परशब्दस्य अर्थः न अन्यः किन्तु संहिता इति महासंज्ञया परशब्दः श्रेष्ठार्थकः। व्याकरणशास्त्रे पाणिनिना यद्यपि लघुसंज्ञा स्वीकृता तथापि महासंज्ञा स्वीकृता। महासंज्ञा नाम अन्वर्थ संज्ञा भवति। व्युत्पत्त्या यः अर्थः समागच्छति स एव अर्थाङ्गीक्रियते। अतएव अत्रापि संहिता इति महासंज्ञा भवति। महासंज्ञया अत्र परशब्दः श्रेष्ठार्थकः। सन्निकर्षे श्रेष्ठत्वं किं भवति इति प्रश्ने अतिशयत्वम् एव श्रेष्ठत्वम्। अतः परशब्दः अतिशयितः इत्यर्थः। अतएव सिद्धान्तकौमुद्यां वृत्तौ अतिशयितः सन्निधिः संहिता इति सूत्रार्थः दीक्षितेन प्रतिपादितः। अतिशयित सन्निधि निरूप्यते। अतिशयित विशेषणेन
एक वर्णो उच्चारण अनंतरम अपरस्य वर्णस्य उच्चारणे अर्धमात्रा काल व्यवधानम अनिवार्यम्। अतः अर्धमात्रा काल व्यवायः स्वभावसिद्धः इति नागेशेन उक्तम्। एकमात्राधिक कालस्य व्यवधाने सन्निधिः अतिशयितो न भवति। अतः एकमात्रावधिक काल व्यवधाने संहिता संज्ञा न स्यात्। अतिशयित अनतिशयित भेदेन सन्निधिः द्विविध। अतः अनतिशय सन्निधेः संहिता वारणाय सूत्रे परविशेषस्य सार्थक्यम् अस्ति। केन संहिता भवति इति प्रश्नः आगच्छति। अत्र निरूप्यते पूर्वस्य परेण वर्णेन प्रायेण संहिता संज्ञा विधीयते। उदाहरणं यथा इको जणचि सूत्रम्। अत्र सूत्रे अचीति निमित्त पद उपादानेन अच् निरूपितस्य एकनिष्ठस्य पूर्वत्वस्य संहिता भवति। यथा दधि युक्त आनय इत्यत्र पूर्वस्य इकारस्य परेण आकारेण संहिता भवति। परंतु नागेशः सन्निकर्षस्तु प्रायः परेण इति उपस्थापयति। अत्र प्रायः इति पदं नागेशेन प्रदत्तम्। किमर्थम् इति चेत् प्रायपदस्य उपादानेन सन्निकर्षः कदाचित् पूर्वेणापि भवति। यथा अवसान संज्ञा विषये परस्य पूर्वेण सन्निकर्षोऽपि संहिता संज्ञा भवति। यथा खरवसानयोर्विसर्जनीयः वावसाने इत्यादौ पूर्वेण परस्य वर्णस्य सन्निकर्षः। शुद्धि उपास्यः इत्यत्र परेण अकारेण पूर्वस्य इकारस्य सन्निकर्षः। अवसान संज्ञा निमित्तानां कार्याणां संहिताधिकारे पाठात् पूर्वेण वर्णेन परस्य वर्णस्य सन्निकर्षोऽपि अवश्यं स्वीकरणीयः। संहिताधिकारे अवसान संज्ञायाः पाठः अयुक्तः इति शंका आगच्छति। शुद्ध्युपास्यः इत्यत्र ईकारोत्तरम् ऊकारस्य सत्ता वर्तते। परत्र वर्णसत्त्वे संहिता संज्ञा चरितार्थ। रामातित्यत्र परवर्णस्य उच्चारणाभावेन विरामस्य सत्वात् अवसान संज्ञा प्राप्नोति। एवंच पूर्वेण वर्णेन साकं परस्य वर्णस्य सन्निकर्षेण संहिता संज्ञापि प्राप्नोति। परसत्वस्थले संहिता संज्ञायाः चरितार्थेन आकड़रादेका इति नियमेन अनवकाशा अवसान संज्ञा संहिता संज्ञां बाध्यते। तत्र निरवकाश विधिः अपवादः भवति। अपवादस्य प्राबल्यमस्ति। अनवकाशा अवसान संज्ञा अपवादत्वात् संहिता संज्ञां बाधेत। यद्यपि वर्णसन्निधेः संहिता संज्ञा वर्णोच्चारण भावस्य च अवसान संज्ञा इति उभयोः संज्ञयोः
विषयभेदः वर्तते। विषयभेदात् बाध्यबाधको भावो न संभवति। तथापि सत्यपि संभवे बाधनं भवति इति भाष्यवचनेन विषयभेदेपि बाधः भवति। तत्र एका परिभाषा वर्तते, येन न प्राप्ते यो विधिरारभ्यते स तस्य बाधको भवति। अर्थात निरवकाश विधि अपवादः इति यः न्यायः वर्तते तस्य परिभाषा रूपा एवं भवति। येन न प्राप्ते यो विधिः आरभ्यते स विधिः तस्य बाधको भवति। अर्थात अवश्यं प्राप्तायां संहिता संज्ञायां अवसान संज्ञा आरभ्यते, अतः अवसान संज्ञा संहिता संज्ञां बाधते। तथा च संहिताधिकारे अवसान संज्ञा निमित्तक कार्याणां पाठो न समीचीनः इति शंका आयाति। अधुना अपरोपि प्रश्नः समागच्छति यत् तत्र बाध्यबाधको भावो कथं संगच्छति। तत्र वासुदेववाचकः यः अकारः वर्तते तस्य संबुद्धौ परवर्णत्वाभावात् पूर्ववर्णत्वाभावात् संहिता संज्ञा न प्राप्नोति। अतएव तत्र अवसान संज्ञायाः चारितार्थ्यम् अस्ति। अवसान संज्ञायाः चारित्यार्थात् अवकाशः विद्यते। अतो एव सः न निरवकाश विधिः अपवादत्वं न संभवति। अतएव अवसान संज्ञा संहिता संज्ञां बाधते इति वक्तुं न शक्यते इति विचारः आगच्छति। परन्तु यद्यपि अपवादो न भवति तथापि अवसान संज्ञायाः परत्वात् विप्रतिषेधे परं कार्यम् इति परिभाषया संहिता संज्ञां बाधते। अतएव संहिताधिकारे अवसान संज्ञा निमित्तक कार्याणां पाठो न समीचीनः इति शंका आयाति। अधुना अस्याः शंकायाः समाधानं क्रियते। वस्तुतः संहिताधिकारे अवसान संज्ञायाः पाठ सामर्थ्येन आकडारात् सूत्रस्य प्रवृत्तिः स्वशास्त्रीय संज्ञा मात्रे भवति इति कल्प्यते। अर्थात आकडारीय संज्ञा विधायक सूत्रांतर्गतत्वेन तानि एव संज्ञा सूत्राणि गृह्यन्ते यानि व्याकरण शास्त्र संज्ञा मात्र बोधकानि भवन्ति। अवसान संहिता संज्ञा द्वयं न केवले व्याकरण शास्त्रे व्यवहृतम् अपितु लोकेपि प्रसिद्धं भवति। तदुक्तं वार्तिक कृताकात्यायनेन संहिता अवसान संज्ञयोः लोकविदितत्वात् अनेन वार्तिकेन उभयोः अवसान संहिता संज्ञयोः लोक प्रसिद्धत्वं सुस्पष्टम्। अतः अत्र आकडारादेका संज्ञा इत्यस्य प्रवृत्तिर्न भवति। तथा च अवसान संज्ञा संहिता संज्ञां न बाधते इति निष्कर्षः। अवसान कार्ये संहिताधिकारस्य अभावः इति शंका आगच्छति। अवसान कार्य विधायक सूत्राणां संहिताधिकारेण सह संबंध एव नास्ति, संबंध एव न कल्प्यते।
तोर्लित्यादौ संहितायामिति अनुवर्तनीयम्। अर्थात यत्र संहितायाः आवश्यकता अस्ति तत्र मंडूकप्लुत्या उपस्थिति भवति। मंडूकप्लुति न्यायेन यथा मंडूकः उत्प्लुत्य उत्प्लुत्य गच्छति तथैव अत्र संहितायाम् इति अधिकारः मंडूकप्लुति न्यायेन तत्र उपतिष्ठते। संहितायाः अभावे तोर्लिसूत्रस्य प्रवृत्तिर्न भवति। अतः अग्निचित् लुनाति इति प्रयोगे संहितायाः अभावात् परसवर्णो न भवति। अतः अवसानकार्ये संहिताधिकारस्य सम्बन्धः एव नास्ति इति शंका आगच्छति। अस्याः शंकायाः समाधानम् उपस्थाप्यते, परन्तु एतत् कथनं न समीचीनम् इति नागेशेन उक्तं। यतः संहिता अवसानसंज्ञयोः बाध्यबाधक भावो नास्ति इति सिद्धः इतः पूर्वं। तेन सर्वं लक्ष्यम् उपपन्नमेव। अस्यां स्थितौ अवसानकार्यं संहिताधिकारे न पठित्वा मंडूकप्लुत्या अनुवर्तनीयं संहितायाम् इति कथनं सर्वाथा अयुक्तमेव। अतः सत्याम् उपपत्तौ मंडूकानुवृत्तेः अयुक्तत्वात् इति नागेशेन प्रोक्तम्। भाष्येपि अयमेव अभिप्रायः ध्वनितः। अधुना सन्निकर्ष शब्दार्थः विविच्यते। संहिता संज्ञायां वर्णस्य सन्निकर्षः अपेक्षितः। सन्निकर्ष शब्दस्य अर्थः संबंधः। वर्णस्य अयं संबंधः कीदृशः? संयोगः समवायो वा इति प्रश्नः आगच्छति। परन्तु अत्र संबंधः न संयोगः न समवायो वा भवितुम् अर्हति। यतोहि वर्णः गुणः भवति। शब्दस्य गुणरूपत्वात् परस्परं संयोगादिना अन्वयो न संभवति। अतः सन्निकर्षः सामीप्यम् इति नागेशेन प्रतिपादितम्। इत्थं परसन्निकर्ष संहिता इति सूत्रस्य व्याख्यानं समाप्तम्। अधुना पाठ्यांश सारः उपस्थाप्यते। परसन्निकर्ष संहिता इति संज्ञासूत्रम्। संहिता संज्ञा विधायकं सूत्रमिदम्। अत्र सूत्रे परशब्दो न अन्यार्थकः अपितु श्रेष्ठार्थकः। सन्निकर्षे श्रेष्ठत्वम् अतिशयितरूपत्वम्। अतः वर्णानाम् अतिशय सन्निधिः संहिता संज्ञः स्यात् इति सूत्रार्थः प्रतिपादितः। एकमात्रा अधिक काल व्यवधाने संहिता न भवति। पूर्वेण परेण वर्णेन परस्य पूर्वेण वर्णेन च संहिता भवति। संहिता अवसान संज्ञाद्वयं व्याकरणशास्त्रे लोके च प्रसिद्धम्। संहिता अवसान संज्ञयोः बाध्यबाधक भावो नास्ति। सन्निकर्षः सामीप्यम्। एवं प्रकारेण व्याख्यानं समाप्तम्।